लोका ददिरे तेज इन्द्रियं शुक्रा दीक्षायै तपसा विमोचनीः आपो विमोग्ध्रीर्मयि तेज इन्द्रियम् अपां पुष्पमस्योषधीनापुं रसः सोमस्य प्रियं दाम अग्ने प्रियतमगुं हविस्वाहा अपां पुष्पमस्योषधीनापुं रसः सोमस्य प्रियं दाम इन्द्रस्य प्रियतमगुं हविस्वाहा अपां पुष्पमस्योषधीनागुं रसः सोमस्य प्रियं दाम विश्वेषां देवानां प्रियतमगुं हविस्वाहा वयग् सोम हृदे तव मनतनुषो प्रियतः प्रजावन्तो असीमहि देवेभ्य पितृभ्य स्वाहा सोऽभ्येभ्य पितृभ्य स्वाहा कव्येभ्य पितृभ्य स्वाहा देवासैहमादयध्वं सौम्यासैहमादयध्वं कव्यासैहमादयध्वम् अनन्तरितापतर सौम्या सोमबीजाम् अवैदो मृत्योरपृतं आगन् वैवस्वदोहनो अभयं कृणोतु पर्णं वनस्पतेरिव अभिनसीयतागुम्रैः सचदां न सचीपतिः परं मृत्यो अनुपरेहि बद्धां यस्ते स्व इतरो देवयानाद् चक्षुष्मदे शृण्वते ते ब्रवीमि मानप्रजागुं रीरिषो मोतवृषान् इदमो श्रेयो वसान मागन्म यद्गो जिद् नजीदस्वजित्यदे पर्णं वनस्पतेरिव अभिनसीयताहुं रजिः सचतां नं सचीपतिः। हरिः ॐ शान्ति शान्ति शान्तिः। गणता सगना भवतु सगनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। तच्चं योरा वृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः मानुषेभ्यः वेदसं तन्नो अर्चतु। ॐ शान्ति शान्ति।